राम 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 सर्वेभ्यः। Ram Ram. We'll start the class first with the revision now, from 41st shloka. Later I will start the new shloka. Just one more minute, I think we'll start the class. Anybody else? Who is the panelist? Other panelist? நம்ம வந்து we'll move on to the 41st shlokama. சரியா? Shri Gurubhyo Namaha. You can raise your hands. Anybody wants to recite? Jayanti Vaidya. Ram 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 ma'am. Can you hear me, ma'am? Ma'am? Can you hear me? Ram Ram, I can hear you, ma. You can start. You can start, ma. प्रचण्डार्तिक्षोभप्रमथनकृते प्रातिभसरित् प्रवाह प्रोद्दण्डीकरण करणजलदाय प्रणमताम् प्रदीपाय प्रौढे भवतमसि कामाक्षि चरणप्रसादोन्मुख्याय बृहयति जनोऽयं जननि ते. Okay, good. 42nd shloka. Ramya Murugesh. नमस्ते भगिनि. नमस्ते मा. मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यै यान्ति परिणति दरिद्राणसुषमा गुणोत्कर्षान् मञ्जीरजकलकलैस्तर्जनपटुः प्रवालङ्कामाक्ष्याः परिहसति पादाब्जयुगली. Good. Next, 43rd shloka. Suguna Sharma. जगद्रक्षा दक्षा जलरुचि शिक्षापटुतरा सुरैर्नम्या रम्या सततमभिगम्या बुधजनैः द्वयी लीला लोला श्रुतिषु सुरपालादिमुकुटी तटी सीमा धाम तव जननि कामाक्षि पदयोः. Please, whoever has recited, unmute yourself after you recite. Mute yourself, otherwise your sound is heard when any other participant is telling. Okay, please unmute yourself and then you can lower your hand also so that other participants will get the chance. Okay. Malini. गिरान्दूरौ चोरौ जडिमतिमिराणां कृतजगत्परित्राणौ श्रोणौ मुनिहृदयलीलैकनिपुणौ नखैस्मेरौ सारौ निगमवचसां खण्डितभवग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये. Good. Lakshmi Padmanabhan. Ram Ram Mami. अविश्रान्तं पङ्कं यदपि कलयन् यावकमयं निरस्यन् कामाक्षि प्रणमनजुषां पङ्कमखिलं तुलाकोटि. Jayanti Vaidya, you have to mute yourself, ma. तुलाकोटिद्वन्द्वं दधदपि च गच्छन्नतुलतां गिरां मार्गं पादः गिरिवरसुते लङ्घयति ते. Very good. 46th shloka. Kamala Shankar. Ram Ram भगिनी. राम राम. चलो. प्रवालं सव्रीढं विपिन विवरे वेपयति या। स्फुरल्लीलं बाला तमपधिकबालं मदति या रुचिं सान्ध्यां मन्ध्यां विरचयति या वर्धयतु सा शिवं मे कामाक्ष्याः पदनलिनपाटल्यलहरी। I think you have to repeat the second line, Ma Kamala, once more. पुरल्लीलं बालातपमधिकबालं मदति या। Now it's right. Okay, fine. Okay, Thank you. 47th shloka, next participant. 47th shloka. I am not able to see the participants. That's what is happening here also. I'm not able to see the Suddenly, raising. it was visible so far, and I was. Some problem. I'm not able to see the participants who have raised the hand here. Attendees, I'm not able to Now see. I'm able to see. I'll do it, ma'am. Okay, you can continue calling them. Jyoti. Ram Ram. Ram Ram. किरञ्ज्योत्स्नारीति नखमुखरुचा हंसमनसां वितन्वानप्रीतिं विकचतरुणां भोरुहरुचिः प्रकाशश्रीपादः तव जननि कामाक्षि तनुते शरत्कालप्रौढिं शशिशकलचूडप्रियतमे। Okay, good. 48th shloka. Next, Devika. Devika? Yes, ma'am. You can tell the 48th shloka, ma. Okay. You can hear me, ma'am? Sure. I'm not. I'm able to hear you. Okay. Thank you. नखन्कूरस्मेरद्युतिविमलगङ्गाम्भसि सुखं स्नानं ज्ञानं मृतमलमास्वाद्य नियतम् उदञ्चन्मञ्जीरस्फुरणमणिदीपे मम मनः योग्ये कामाक्ष्याः चरणमणिहर्म्ये विहरताम्। Few mistakes you've done. Let me ask one more participant to tell the same shloka. You can listen to them, okay? Hrasva, Dirgha, Yes. and Saptas, okay? Huh? Okay, Yes. good. Yes, ma'am. 48th shloka, again repeat next participant. You can repeat the same Radha. shloka. Radha. Same shloka, ma. Are you able to hear? Yes, you can. Namaste, madam. नखां कूरस्मेरज्युतिविमलगङ्गाम्भसि सुखं कृतस्नानं ज्ञानामृतममलमास्वाद्य नियतम् उदञ्चान्मञ्जीरस्फुरणमणिदीपे मम मनः मनोज्ञे कामाक्ष्याः चरणमणिहर्म्ये विहरताम्। It is Manjira, right? Both of you, you are telling Manjira. Udanchan Manjira. Udanchan Manjira. Okay. Udanchan Manjira. Okay, in 42nd shloka, I think Manjira is coming. So I'm getting confused. Okay, 49th shloka, next participant. Janaki. Janaki? Radha, you can mute yourself. Okay, sir. Okay, madam. Can you hear me? Janaki, I can hear you. Can tell. Namaskaram. Bhavam bodhau naukam jadima vipine pavakashikham amartyendradinam adhimukutamat तं सकलिकां जगत्तापे ज्योत्स्नामृतकवच पञ्जरपुटे सुखस्त्रीं कामाक्ष्याः मनसि कलये पादयुगलीम्। Okay, good. For 50th shloka. Uma Devi. Ram Ram. भवां भोदौ। Next 50th shloka, ma. परात्मप्राकाश्य प्रतिफलनचुञ्चुः प्रणमतां मनोज्ञस्त्वत्पादः मणिमुकुरमुद्रां कलयते यदीयां कामाक्षि प्रकृतिमसृणाशोधकदशां विधातुं चेष्टन्ते बलरिपुवधूटीकचभराः। Okay, good. We'll move on to the new shloka. Afterwards, if you want to revise again, we'll revise the last 10 shlokas again once more with other set of participants. Okay, so that it will be easy for you to give the Parayanam test, not the Parayanam test, memory test, whoever is going. Huh? Okay. Have they announced the test dates and all? Not yet, ma'am. Not yet, no? Okay. Okay, fine. Samhita must have joined. Is she available? Samhita. Samhita, you can repeat, ma. Now. Avishrantam. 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 Tishthan. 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 Avishrantam tishthan. Avishrantam tishthan. Avishrantam tishthan. Akritakavachah. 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 Kandaraputi. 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 Akritakavachah Kandaraputi. Akritakavachah Kandaraputi. Akritakavachah Kandaraputi. Avishrantam tishthan. Akritakavachah Kandaraputi. Avishrantam tishthan. Akritakavachah Kandaraputi. Avishrantam tishthan. Akritakavachah Kandaraputi. Kutirantah. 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 Praudham. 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 Kutirantah praudham. Kutirantah praudham. Kutirantah praudham. Nakharuchi. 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 Satalim. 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 Prakatayan. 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 Nakharuchi satalim prakatayan. Nakharuchi satalim prakatayan. Nakharuchi satalim prakatayan. Kutirantah praudham nakharuchi satalim prakatayan. Kutirantah praudham nakharuchi satalim prakatayan. Kutirantah praudham nakharuchi satalim prakatayan. Prachandam. प्रचण्डं प्रचण्डं। खण्डत्वं खण्डत्वं खण्डत्वं। प्रचण्डं खण्डत्वं। प्रचण्डं खण्डत्वं। प्रचण्डं खण्डत्वं। In Janaki Shivasubramaniam, you have to mute yourself, ma. Nayatu mama. नयतु मम नयतु मम। कामाक्षितरसा। कामाक्षितरसा कामाक्षितरसा। नयतु मम कामाक्षितरसा। नयतु मम कामाक्षितरसा। नयतु मम कामाक्षितरसा। तमो वेतण्डेन्द्रं। तमो वेतण्डेन्द्रं। तमो वेतण्डेन्द्रं। तव चरण। तव चरण तव चरण। कण्ठीरवपतिः। कण्ठीरवपतिः कण्ठीरवपतिः। तव चरण कण्ठीरवपतिः। तव चरण कण्ठीरवपतिः। तव चरण कण्ठीरवपतिः। Bharati, can you mute Janaki Sivasubramaniam? Janaki Sivasubramaniam, you have to mute yourself, otherwise I could hear. I'm not able to figure out how to mute. Ah, you have muted. Muted, ma'am. You have done it. You have muted. Bharati, you done it. Okay, fine. Fine. Avishrantan tishthan akritagavachah kandaraputi puti. Ah, wait. You have to join them. Akritagavachah kandaraputi kutirantah praudham nakharuchi satalim prakatayan. Repeat. अविश्रान्तं तिष्ठन् अकृतकवचः कन्दरपुटी कुटीरान्तः प्रौढां नखरुचिसटालीं प्रकटयन्। अविश्रान्तं तिष्ठन् अकृतकवचः कन्दरपुटी कुटीरान्तः प्रौढां नखरुचिसटालीं प्रकटयन्। प्रचण्डं खण्डत्वं नयतु मम कामाक्षितरसा तमो वेतण्डेन्द्रं तव चरणकण्ठीरवपतिः। प्रचण्डं खण्डत्वं नयतु मम कामाक्षितरसा तमो वेतण्डेन्द्रं तव चरणकण्ठीरवपतिः। प्रचण्डं खण्डत्वं नयतु मम कामाक्षितरसा तमो वेतण्डेन्द्रं तव चरणकण्ठीरवपतिः। You can recite the shloka, full shloka, ma'am. अविश्रान्तं तिष्ठन् अकृतकवचः कन्दरपुटी कुटीरान्तः प्रौढां नखरुचिसटालीं प्रकटयन्। प्रचण्डं खण्डत्वं नयतु मम कामाक्षितरसा तमो वेतण्डेन्द्रं तव चरणकण्ठीरवपतिः। Bharati, you can recite once. अविश्रान्तं तिष्ठन् अविश्रान्तं तिष्ठन् अकृतकवचः कन्दरपुटी कुटीरान्तः प्रौढां नखरुचिसटालीं प्रकटयन्। प्रचण्डं खण्डत्वं नयतु मम कामाक्षि तरसा तमो वेतण्डेन्द्रं तव चरणकण्ठीरवपतिः. Okay, we'll move on to the next shloka, 52nd. Purastat Bharati, you can tell now. पुरस्तात् पुरस्तात् Kamakshi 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 Purastat Kamakshi पुरस्तात् कामाक्षी पुरस्तात् कामाक्षी Prachura Rasam Rasam प्रचुररसं प्रचुररसं Akhandalapuri आखण्डलपुरी आखण्डलपुरी Prachurarasamakhandalapuri प्रचुररसमाखण्डलपुरी प्रचुररसमाखण्डलपुरी Purandhrinam पुरन्ध्रीणां पुरन्ध्रीणां Lasyam लास्यं लास्यं Purandhrinam Lasyam पुरन्ध्रीणां लास्यं पुरन्ध्रीणां लास्यं Tava Lalitam तव ललितं तव ललितं Alokya Shanakaihi आलोक्य शनकैः आलोक्य शनकैः तव ललितमालोक्य शनकैः तव ललितमालोक्य शनकैः तव ललितमालोक्य शनकैः नखश्रीभिः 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 स्मेरा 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 नखश्रीभिः स्मेरा नखश्रीभिः स्मेरा नखश्रीभिः स्मेरा बहुवितनुते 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 नूपुररवैः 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 बहुवितनुते नूपुररवैः बहुवितनुते नूपुररवैः बहुवितनुते नूपुररवैः चमत्कृत्या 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 शङ्के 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 चमत्कृत्या शङ्के चमत्कृत्या शङ्के चमत्कृत्या शङ्के चरणयुगली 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 चाटुरचनाः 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 चरणयुगली चाटुरचनाः चरणयुगली चाटुरचनाः चरणयुगली चाटुरचनाः पुरस्तात् कामाक्षि। प्रचुररसमाखण्डलपुरी पुरन्ध्रीणाल्लास्यं तव ललितमालोक्य शनकैः। पुरस्तात् कामाक्षि प्रचुररसमाखण्डलपुरी पुरन्ध्रीणाल्लास्यं तव ललितमालोक्य शनकैः। पुरस्तात् कामाक्षि प्रचुररसमाखण्डलपुरी पुरन्ध्रीणाल्लास्यं तव ललितमालोक्य शनकैः। नखश्रीभिस्मेरा बहुवितनुते नूपुररवैः चमत्कृत्याशङ्के चरणयुगली चाटुरचनाः। नखश्रीभिस्मेरा बहुवितनुते नूपुररवैः चमत्कृत्याशङ्के चरणयुगली चाटुरचनाः। नखश्रीभिस्मेरा बहुवितनुते नूपुररवैः चमत्कृत्याशङ्के चरणयुगली चाटुरचनाः। You can recite once fully. पुरस्तात् कामाक्षि प्रचुररसमाखण्डलपुरी पुरन्ध्रीणाल्लास्यं तव ललितमालोक्य शनकैः। नखश्रीभिस्मेरा बहुवितनुते नूपुररवैः चमत्कृत्याशङ्के चरणयुगली चाटुरचनाः। You have to mute Devika also, I think, Bharati. Yes, ma'am. Samhita, you can recite the same shloka, ma, once. पुरस्तात् कामाक्षि प्रचुररसमाखण्डलपुरी पुरन्ध्रीणाल्लास्यं तव ललितमालोक्य शनकैः। नखश्रीभिस्मेरा बहुवितनुते नूपुररवैः चमत्कृत्याशङ्के चरणयुगली चाटुरचनाः। Okay, good. We'll move on to the 53rd shloka. Samhita, you can repeat. Sarojam. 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 Nindanti. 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 Sarojan nindanti. Sarojan nindanti. Sarojan nindanti. Nakhakirana. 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 Karpura shishira. Karpura shishira. Karpura shishira. Nakhakirana Karpura shishira. Nakhakirana Karpura shishira. Nakhakirana Karpura shishira. Nishikta. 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 Mararehe. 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 Nishikta Mararehe. Nishikta Mararehe. Nishikta Mararehe. Mukuta. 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 Shashirekha. शशिरेखा शशिरेखा। हिमजलैः हिमजलैः हिमजलैः। मुकुटशशिरेखा हिमजलैः। मुकुटशशिरेखा हिमजलैः। मुकुटशशिरेखा हिमजलैः। स्फुरन्ति स्फुरन्ति स्फुरन्ति। कामाक्षि कामाक्षि कामाक्षि। स्फुरन्ति कामाक्षि। स्फुरन्ति कामाक्षि। स्फुरन्ति कामाक्षि। स्फुटरुचिमये स्फुटरुचिमये स्फुटरुचिमये। पल्लवचये पल्लवचये पल्लवचये। स्फुटरुचिमये पल्लवचये। स्फुटरुचिमये पल्लवचये। स्फुटरुचिमये पल्लवचये। तवाधत्ते तवाधत्ते तवाधत्ते। मैत्रीं मैत्रीं मैत्रीं। तवाधत्ते मैत्रीं। तवाधत्ते मैत्रीं। तवाधत्ते मैत्रीं। पथिक सुदृशा पथिकसुदृशा पथिकसुदृशा। पादयुगली पादयुगली पादयुगली। पथिकसुदृशा पादयुगली। पथिकसुदृशा पादयुगली। पथिकसुदृशा पादयुगली। सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्ता मारारेः मुकुटशशिरेखा हिमजलैः। सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्ता मारारेः मुकुटशशिरेखा हिमजलैः। सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्ता मारारेः मुकुटशशिरेखा हिमजलैः। स्फुरन्ति कामाक्षि स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्रीं पथिकसुदृशा पादयुगली। स्फुरन्ति कामाक्षि स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्रीं पथिकसुदृशा पादयुगली। स्फुरन्ति कामाक्षि स्फुटरुचि பா வந்து கரெக்டா சொல்லுங்கன்னு. ப ப அந்த இடத்துல அடிச்சு சொல்லணும். स्फुरन्ति कामाक्षि स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्रीं पथिकसुदृशा पादयुगली। சரி ஃபுல்லா சொல்லுங்க. सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्ता मारारेः मुकुट स्फुटशशिरेखा हिमजलैः स्फुरन्ती कामाक्षि स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्रीं पथिकसुदृशा पादयुगली. Good. Same shloka, Bharati, you can repeat, ma. सरोजन्निन्दन्ती नखकिरणकर्पूरशिशिरा निषिक्ता मारारेः मुकुटशशिरेखा हिमजलैः स्फुरन्ती कामाक्षि स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्रीं पथिकसुदृशा पादयुगली. Okay, we'll move on to the 54th shloka. Bharati, you yourself can repeat. Natanam नतानां नतानां sampattehe सम्पत्तेः सम्पत्तेः anavaratam अनवरतम् अनवरतम् आकर्षण japah आकर्षणजपः आकर्षणजपः अनवरतमाकर्षण japah अनवरतमाकर्षणजपः अनवरतमाकर्षणजपः प्ररोहत् संसार प्ररोहत् संसार प्ररोहत् संसार प्रसरगरिम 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 स्तम्भन japah स्तम्भनजपः स्तम्भनजपः प्ररोहत् संसार प्रसरगरिमस्तम्भन japah प्ररोहत् संसार प्रसरगरिमस्तम्भनजपः प्ररोहत् संसार प्रसरगरिमस्तम्भनजपः नतानां सम्पत्तेः अनवरतमाकर्षण japah प्ररोहत् संसार प्रसरगरिम स्तम्भन japah नतानां सम्पत्तेः अनवरतमाकर्षणजपः प्ररोहत् संसार प्रसरगरिमस्तम्भनजपः नतानां सम्पत्तेः अनवरतमाकर्षणजपः प्ररोहत् संसार प्रसरगरिमस्तम्भनजपः त्वदीयः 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 कामाक्षि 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 त्वदीयः कामाक्षि त्वदीयः कामाक्षि त्वदीयः कामाक्षि स्मरहर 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 मनोमोहन japah मनोमोहनजपः मनोमोहनजपः स्मरहर मनोमोहन japah स्मरहर मनोमोहनजपः। स्मरहर मनोमोहनजपः पटीयान्नः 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 पायात् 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 पटीयान्नः पायात् पटीयान्नः पायात् पटीयान्नः पायात् पदनलिन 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 मञ्जीरनिनदः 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 पदनलिन मञ्जीरनिनदः पदनलिन मञ्जीरनिनदः पदनलिन मञ्जीरनिनदः त्वदीयः कामाक्षि स्मरहर मनोमोहनजपः पटीयान्नः पायात् पदनलिन मञ्जीरनिनदः त्वदीयः कामाक्षि स्मरहर मनोमोहनजपः पटीयान्नः पायात् पदनलिन मञ्जीरनिनदः त्वदीयः कामाक्षि स्मरहर मनोमोहनजपः पटीयान्नः पायात् पदनलिन मञ्जीरनिनदः। You can recite fully first. नतानां सम्पत्तेः अनवरतमाकर्षणजपः प्ररोहत्संसारप्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षि स्मरहर मनोमोहनजपः पटीयान्नः पायात् पदनलिन मञ्जीरनिनदः। Okay, good. Samhita, you can recite this shloka once. नतानां सम्पत्तेः अनवरतमाकर्षणजपः प्ररोहत्संसारप्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षि स्मरहर मनोमोहनजपः पटीयान्नः पायात् पदनलिन मञ्जीरनिनदः। Okay, 56th shloka. Samhita, you can repeat. Huh? वितन्वीथा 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 नाथे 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 वितन्वीथा नाथे वितन्वीथा नाथे वितन्वीथा नाथे मम शिरसि मम शिरसि मम शिरसि कामाक्षि कृपया कामाक्षि कृपया कामाक्षि कृपया मम शिरसि कामाक्षि कृपया मम शिरसि कामाक्षि कृपया मम शिरसि कामाक्षि कृपया पदाम्भोज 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 न्यासं न्यासं न्यासं। पदाम्भोजन्यासम्। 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 पशुपरिबृढ। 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 प्राणदयिते। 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 पशुपरिबृढ प्राणदयिते। पशुपरिबृढ प्राणदयिते। पशुपरिबृढ प्राणदयिते। वितन्वीथानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिबृढ प्राणदयिते। वितन्वीथानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिबृढ प्राणदयिते। वितन्वीथानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिबृढ प्राणदयिते। पिबन्तः। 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 यन्मुद्रां। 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 पिबन्तो यन्मुद्रां। पिबन्तो यन्मुद्रां। पिबन्तो यन्मुद्रां। प्रकटं। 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 उपकम्पा। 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 परिसरं। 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 प्रकटमुपकम्पा परिसरं। प्रकटमुपकम्पा परिसरं। प्रकटमुपकम्पा परिसरं। दृशा। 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 नानन्द्यन्ते। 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 दृशा नानन्द्यन्ते। दृशा नानन्द्यन्ते। दृशा नानन्द्यन्ते। नलिनभव। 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 नारायणमुखाः। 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 नलिनभव नारायणमुखाः। नलिनभव नारायणमुखाः। नलिनभव नारायणमुखाः। पिबन्तो यन्मुद्रां प्रकटमुपकम्पा परिसरं दृशानानन्द्यन्ते नलिनभव नारायणमुखाः। पिबन्तो यन्मुद्रां प्रकटमुपकम्पा परिसरं दृशानानन्द्यन्ते नलिनभव नारायणमुखाः। पिबन्तो यन्मुद्रां प्रकटमुपकम्पा परिसरं दृशानानन्द्यन्ते नलिनभव नारायणमुखाः। Recite the shloka. वितन्वीथानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिबृढप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पापरिसरं दृशानानन्द्यन्ते नलिनभवनारायणमुखाः. Good. Repeat the same shloka, Bharati. After that, Samhita, you can tell all the 5 shlokas today. Okay? वितन्वीथानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिबृढप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पापरिसरं दृशानानन्द्यन्ते नलिनभवनारायणमुखाः. Okay. We'll finish up the new shloka with 55th shloka. We'll finish. Okay. 51 to 55. Now Samhita will recite. अविश्रान्तं तिष्ठन् अकृतकवचः कन्दरकुटी कुटीरान्तः प्रौढां नखरुचिसटालीं प्रकटयन् प्रचण्डं खण्डत्वं नयतु मम कामाक्षि तरसा तमो वेतण्डेन्द्रं तव चरणकण्ठीरवपतिः. Next. पुरस्तात् कामाक्षि प्रचुररसमाखण्डलपुरी पुरन्ध्रीणाल्लास्यं तव ललितमालोक्य शनकैः नखश्रीभिः स्मेरा बहुवितनुतेनूपुररवैः चमत्कृत्याशङ्के चरणयुगली चाटुरचनाः. सरोजं निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्तामारारेः मुकुटशशिरेखा हिमजलैः स्फुरन्ती कामाक्षि स्फुटरुचिमये पल्लवचये तवाधत्ते मैत्री पथिकसुदृशा पादयुगली. नतानां सम्पत्तेः अनवरतमाकर्षणजपः प्ररोहत्संसारप्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षि स्मरः रमणो मोहनजपः पटीयान्नः पायात् पदनलिनमञ्जीरनिनदः. वितन्वीथानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासं पशुपरिबृढप्राणदयिते पिबन्तो यन्मुद्रां प्रकटमुपकम्पापरिसरं दृशानानन्द्यन्ते नलिनभवनारायणमुखाः. Actually, for Anuswaras, in some places, you are missing that Parasavarna, Paravarna. First shloka. For example, just சொல்றேன் இது. அப்படி சொன்னா தப்பு இல்லை. சரோஜம் நிந்தந்திங்கிறத சரோஜன் நிந்தந்தி சொல்றோம் இல்லையா? அந்த மாதிரி அவிஸ்ராந்தன் திஷ்டன். சில இடத்துல அது நமக்கு ஆட்டோமேட்டிக்கா வந்துடும் இம்முன்னு. அது சொன்னா தப்பு கிடையாது. ஆனா ஒரே எதிராக கன்சிஸ்டண்டா போறதுக்காக இந்த பரசவர்ணத்தை யூஸ் பண்ணிக்கணும். பரவர்ணத்துல என்ன இருக்கோ அது மாதிரி. சரியா? சரி, right, okay. I think time is up today. We'll end the class by now. We'll meet next week. Okay, next week, next 5 shlokas I'll be teaching, but 50 shlokas test dates will be announced as soon as possible, and I'll consult with Vyoma whether they need Parayan tests also. I'll check with them, and you'll get the information later through email and WhatsApp also. Okay? Ram Ram Ram. Buddhirbalam yashodhairyam nirbhayatvam arogata ajadyam vakpatutvam cha hanumat smaranad bhavet manojavam martatulya vegam jitendriyam buddhimatam varishtham vatatmajam vanarayutha mukhyam श्रीरामदूतं शिरसा नमामि। श्रीरामदूतं शरणं प्रपद्ये। जय सीताराम। राम राम राम। पुनर्मिलामः।